శ్రీ త్రిపుర సుందరి మానస పూజా స్తోత్రం. మమ న భజన శక్తి పాదయోస్తేన భక్తి న చ విషయ విరక్తి ధ్యాన యోగేన రక్తి ఇతి మనసి సదాహం చింతయన్నాద్య శక్తే రుచిరవచన పుష్పైరర్చనం సంచినోమి వ్యాప్తం హాటక విగ్రహైర్జలచరైరారూఢ దేవవ్రజైః పోతైరాకులితాంతరం మణిధరైర్భూమిధరైర్భూషితం ఆరక్తామృతసింధుముద్ధురచలద్వీచీచయ వ్యాకుల వ్యోమానం పరిచింత్య సంతతమహో చేతః కృతార్థీ భవ తస్మిన్నుజ్వలరత్నజాలవిలసత్ కాంతిच्छटाभिस्फुटं कुर्वाणं वियदिन्द्रचापनिचयैराच्छादितं सर्वतः उच्चैःशृङ्गनिषण्णदिव्यवनिता बृन्दावनप्रोल्लसत् गीताकर्णननिश्चलाखिलमृगं द्वीपं नमस्कुर्महे जातिपाटलचम्पकादिसुमनः सौरभ्य संभावितं ह्रीङ्कारध्वनिकण्ठकोकिल कुहू प्रोल्लासिचूतद्रुमम् आविर्भूतसुगन्धिचन्दनवनं दृष्टिप्रियं नन्दनं चञ्चलचञ्चरीकचटुलं चेतश्चिरं चिन्तया परिपतितपरागैः पाटलक्षोणिभागो विकसितकुसुमोच्चैः पीतचन्द्रार्करश्मिः अनुशुकपिकराजीकूजितैः श्रोत्रहारी स्फुरतु हृदि मदीये नूनमुद्यानराजः रम्यद्वारपुरप्रचारतमसां संहारकारि प्रभा स्फुजत्तोरणभारहारक महाविस्तारहारद्युते क्षोणीमण्डलहेमहारविलसत् संसारपारप्रदा प्रोद्यद्भक्तमनोविकार कनकप्राकार तुभ्यं नमः उद्यत्कान्तिकलापकल्पितनभस्फूर्जद्वितानप्रभः सत्कृष्णा गुरुधूपवासित वियत्काष्ठान्तरे विश्रुतः सेवायात समस्तदैवतगणैरासेव्यमानो निशं सोऽयं श्रीमणिमण्टपोनवरतं मच्चेतसीद्योततां क्वापि प्रोद्भटपद्मरागकिरण व्रातेन सन्ध्यायुतं कुत्रापि स्फुटविस्फुरन्मरकतद्युत्यातमिस्रायितं मध्यालम्बि विशालमौक्तिकरुचा ज्योत्स्नायितं कुत्रचित् मातः श्रीमणिमन्दिरं तव सदा वन्दामहे सुन्दरम् उत्तुङ्गालय विस्फुरन्मरकत प्रोद्यत्प्रभामण्डला न्यालोक्याङ्कुरितोत्सवैर्नवतृणाकीर्णस्थलीशङ्कया नीतो वाजिभिरुत्पथं बत रथः सूतेन तिग्मद्युते वल्गावल्गितहस्तमस्तशिखरं कष्टैरितः प्राप्यते मणिसदनसमुद्यत्कान्तिधारानुरक्ते वियति चरमसन्ध्या शङ्किनो भानुरथ्या शिथिलितगतकुप्यत्सूतहुङ्कारनादैः कथमपि मणिगेहादुच्चतैरुच्चलन्ति भक्त्या किं नु समर्पितानि बहुधा रत्नानि पादोधिना किं वारोहणपर्वतेन सदनं यैर्विश्वकर्मा करोत् आज्ञातं गिरिजे कटाक्षकलया नूनं त्वया तोषिते शम्भौ नृत्यति नागराजफणिनाकीर्णामणिश्रेणयः विदूरमुक्तवाहनैर्विनम्रमौलिमण्डलैः निबद्धहस्तसम्पुटैः प्रयत्नसंयतेन्द्रियैः विरिञ्चि विष्णुशङ्करादिभिर्मुदा तवाम्बिके प्रतीक्ष्यमाणनिर्गमो
विभाति रत्नमण्डपः ध्वनन् मृदङ्गकाहलः प्रगीतकिन्नरीगणः प्रनृत्तदिव्यकन्यकः प्रवृत्तमङ्गलक्रमः प्रकृष्टसेवकव्रज प्रहृष्टभक्तमण्डलो मुदे ममास्तु सन्ततं त्वदीयरत्नमण्डपम् प्रवेशनिर्गमाकुलैः स्वकृत्य रक्तमानसैः बहिः स्थितामरावळि विधीयमानभक्तिभिः विचित्रवस्तुभूषणैरुपेतमङ्गनाजनैः सदा करोतु मङ्गलं ममेघरत्नमण्टपः सुवर्णरत्नभूषितैर्विचित्रवस्त्रधारिभिः गृहीतैः हेमयष्टिभिर्निरुद्ध सर्वदेवतैः असङ्ख्यसुन्दरीजनैः पुरस्थितैरधिष्ठितो मदीयमेतु मानसं त्वदीयतुङ्गतोरणः इन्द्रादींश्च दिगीश्वरान् सह परिवारानधो सायुधान् योषिद्रूपधरान् स्वदिक्षु निहितान् संचिन्त्य हृत्पङ्कजे शङ्खे श्रीवसुधारय वसुमतीयुक्तं च पद्मं स्मरन् कामं नौमि रतिप्रियं सहचरं प्रीत्या वसन्तं भजे गायन्ति कलवीणयाति मधुरं हुङ्कारमातन्वतीः द्वाराभ्यासकृतस्थितिरिह सरस्वत्यादिकाः पूजयन् द्वारे नौमि मदोन्मदं सुरगणाधीशं मदेनोन्मदां मातङ्गीमसिताम्बरां परिलसन्मुक्ता विभूषां भजे कस्तूरिकाश्यामलकोमलाङ्गीं कादम्बरीपानमदालसाङ्गी वामस्तनालिङ्गितरत्नवीणां मातङ्गकन्यां मनसा स्मरामि विकीर्णचिकुरोत्करे विगलिताम्बराडम्बरे मदाकुलितलोचने विमलभूषणोद्भासिनि तिरस्करिणि तावकं चरणपङ्कजं चिन्तयन् करोमि पशुमण्डली मलिकमोहदुग्धाशयां प्रमत्तवारुणीरसैर्विघूर्णमानलोचनाः प्रचण्डदैत्यसूदनाः प्रविष्टभक्तमानसाः उपोढकज्जलच्छविच्छटा विराजविग्रहाः कपालशूलधारिणीस्तुवे त्वदीयदूतिकाः स्फूर्जन्नव्ययवाङ्कुरोपलसिता भोगैः पुरस्थापितैः दीपोद्भासि शरावशोभितमुखैः कुम्भैर्नवैः शोभिना स्वर्णाबद्धविचित्ररत्नपटली चञ्चत्कवाटश्रिया युक्तं द्वारचतुष्टयेन गिरिजे वन्दे मणिमन्दिरम् आस्तीर्णारुणकम्बलासनयुतं पुष्पोपहारान्वितं दीप्तानेकमणिप्रदीपसुभगं राजद्विमानोत्तमं धूपोद्भासि सुगन्धसम्भ्रममिलत् भृङ्गावलीगुञ्जितं कल्याणं वितनोतु मे नवरतं श्रीमण्टपाभ्यन्तरम् कनकरचिते पञ्चप्रेतासनेन विराजिते मणिगणचिते रक्तश्वेताम्बरास्तरणोत्तमे कुसुमसुरभौ तल्पे दिव्योपधानसुखावहे हृदयकमले प्रादुर्भूतां भजे परदेवतां सर्वाङ्गस्थितिरम्यरूपरुचिरां प्रातः समभ्युत्थितां जृम्भामञ्जुमुखाम्बुजां मधुमद व्याघूर्णदक्षित्रयां सेवायात समस्तसन्निधिसखीन् सम्भावयन्तीं दृशा सम्पश्यन् परदेवतां परमहो मन्ये कृतार्थं जनुः उच्चैस्तोरणवर्तिवाद्यनिवह ध्वाने समुजृम्भिते भक्तैर्भूमिविलग्नमौलिभिरलं दण्डप्रणामे कृते
नानारत्नसमूहनद्ध कनकस्थालीसमुद्भासितां प्रातस्ते परिकल्पयामि गिरिजे नीराजनामुज्ज्वलां पाद्यं ते परिकल्पयामि पदयोरर्घ्यं तथा हस्तयोः सौधीभिर्मधुपर्कमम्बमधुरं धाराभिरास्वादया तोयेनाचमनं विधेहि शुचिना गाङ्गेन मत्कल्पितं साष्टाङ्गं प्रणिपातमीश दयिते दृष्ट्या कृतार्थीकुरु मातः पश्य मुखाम्बुजं सुविमले दत्तं मया दर्पणे देवि स्वीकुरु दन्तधावनमिदं गङ्गाजलेनान्वितं सुप्रक्षालितमाननं विरचयन् स्निग्धाम्बरप्रोञ्छनं द्रागङ्गीकुरु तत्त्वमम्ब मधुरं ताम्बूलमास्वादय निधेहि मणिपादुकोपरि पदाम्बुजं मज्जना लयं व्रजशनैः सखीकृतकराम्बुजालम्बनं महेशि करुणानिधे तव दृगं तपातोत्सुकान् विलोकयमनागमूनुभयसंस्थितान् देवतान् हेमरत्नवर्णेन वेष्टितं विस्तृतारुणवितानशोभितं सज्ज सर्वपरिचारिकाजनं पश्य मज्जनगृहं मनोमम कनककलशजालस्फाटिकस्नानपीठा द्युपकरणविशालं गन्धमत्तालिमालं स्फुरदरुणवितानं मञ्जुगन्धर्वगानं परमशिवमहेते मज्जनागारमेहि पीनोत्तुङ्गपयोधरः परिलसत् सम्पूर्णचन्द्रानना रत्नस्वर्णविनिर्मितप्रविलसत् सूक्ष्माम्बर प्रावृताः हेमस्नानघटिः तथा मृदुपटीरुद्वर्तनं कौसुमा तैलं कंकतिकां करेषु दधतीर्वन्देऽम्बते दासकाः तत्र स्फाटिकपीठमेत्यशनकैरुत्तारितालं कृतिः नीचैरुज्झितकञ्चुकोपरिहिता रक्तोत्तरीयाम्बरा वेणीबन्धमपास्य कङ्कतिकया केशप्रसादं मनाक् कुर्वाणा परदेवता भगवती चित्ते मम द्योतताम् अभ्यङ्गं गिरिजे गृहाण मृदुना तैलेन सम्पादितं काश्मीरैरगुरुद्रवैर्मलयजैरुद्वर्तनं कारय गीते किं नरकामिनीभिरभितो वाद्ये मुदा वादिते नृत्यन्तीमिह पश्य देवि पुरतो दिव्याङ्गनामण्डलीं कृतपरिकरबन्धास्तुङ्गपीनस्तनाढ्या मणिनिवहनिबद्धा हेमकुम्भिर्दधाना सुरभिसलिलनिर्यद्गन्धलुब्धालिमाला सविनयमुपतस्थुः सर्वतः स्नानदास्यः उद्गन्धैरगुरुद्रवैः सुरभिणा कस्तूरिकावारिणा स्फुर्जत्सौरभयक्ष कर्दमजलैः काश्मीरनीरैरपि पुष्पाम्भोभिरशेषतीर्थसलिलैः कर्पूरपाथोभरैः स्नानं ते परिकल्पयामि गिरिजे भक्त्या तदङ्गीकुरु प्रत्यङ्गं परिमार्जयामि शुचिना वस्त्रेण सम्प्रोञ्छनं कुर्वे केशकलापमायततरं धूपोत्तमैर्धूपितम् आलीवृन्दविनिर्मितां यवनिकामास्थाप्य रत्नप्रभं भक्तत्राणपरे महेश गृहिणी स्नानाम्बरं मुच्यतां पीठं ते परिकल्पयामि निबिडं चण्डान्तकं चण्डिके सूक्ष्मं स्निग्धमुरीकुरुष्व वसनं सिन्धूरपूरप्रभम् मुक्तारत्नविचित्रहेमरचना चारुप्रभाभास्वरं नीलं कञ्चुकमर्पयामि गिरिसप्राणप्रिये सुन्दरि विलुलितचिकुरेण छादितां सप्रदेशे
मणिनिकरविराजत् पादुकान्यस्तपादे सुललितमवलम्ब्य द्राक्सखीमंसदेशे गिरिसगृहिणि भूषा मण्टपाय प्रयाहि लसत्कनककुट्टिमस्फुरदमन्दमुक्तावळी समुल्लसितकान्तिभिः कलितशक्रचापव्रजे महाभरणमण्डपे निहितहेमसिंहासनं सखीजनसमावृतं समधितिष्ठकात्यायनि स्निग्धं कङ्कतिकामुखेन शनकैः संशोध्य केशोत्करं सीमन्तं विरचय्य चारुविमलं सिन्दूररेखाञ्चितं मुक्ताभिर्ग्रथितालकां मणिचितैः सौवर्णसूत्रैः स्फुटं प्रान्ते मौक्तिकगुच्छकालवतिकां ग्रध्नामि वेणीमिमां विलम्बिवेणी भुजगोत्तमाङ्गा स्फुरन्मणिभ्रान्तिमुपानयन्तं स्वरोचिषोल्लासितकेशपासं महेशि चूडामणिमर्पयामि त्वामाश्रयद्भिः कबरीतमिस्रैः बन्दीकृतं द्रागिव भानुबिम्बं मृडानि चूडामणिमादधानं वन्दामहे तावकमुत्तमाङ्गं स्वमध्यबद्धहाटकस्फुरन्मणिप्रभाकुलं विलम्बिमौक्तिकच्छटा विराजितं समन्ततः निबद्धलक्षचक्षुषा भवेन भूरि भावितं समर्पयामि भास्वरं भवानि फालभूषणं मीनाम्भोरुहखञ्जरीटसुषमा विस्तारविस्मारके कुर्वाणे किल कामवैरिमनसः कन्दर्पबाणप्रभां माध्वीपानमदारुणेति चपले दीर्घे दृगम्भोरुहे देवी स्वर्णशलाकयोर्जितमिदं दिव्याञ्जनं दीयतां मध्यस्थारुणरत्नकान्तिरुचिरां मुक्तामुखोद्भासितां दैवाद्भार्गवजीवमध्यगरवेर्लक्ष्मीमथ कुर्वतीम् उत्सिक्ताधरबिम्बकान्तिविसरैर्भौमी भवन्मौक्तिकां मद्दत्तामुररीकुरुष्व गिरिजे नासा विभूषामिमाम् उडुकृतपरिवेशस्पर्धया शीतभानो रिव विरचितदेहद्वन्द्वमादित्यबिम्बम् अरुणमणिसमुद्यत्प्रान्तविभ्राजिमुक्तं स्रवसि परिनिधेः स्वर्णताटङ्कयुग्मं मरकतवरपद्मरागहीरोद्धित गुलिकात्रितयावनद्धमध्यं वितत विमलमौक्तिकं च कण्ठाभरणमिदं गिरिजे समर्पयामि नानादेशसमुद्धितैः मणिगणप्रोद्यत्प्रभामण्डलव्याप्तैराभरणैः विराजितगलान्मुक्ताच्छटालङ्कृतां मध्यस्थारुणरत्नकान्तिरुचिरां प्रान्तस्थमुक्ताफलव्रातामम्बचतुष्किकां परशिवे वक्षस्थले स्थापय अन्योन्यं प्लावयन्ती सततपरिचलत् कान्तिकल्लोलजालैः कुर्वाणा मज्जदन्तः करणविमलतां शोभितेव त्रिवेणी मुक्ताभिः पद्मरागैर्मरकतमणिभिर्निर्मिता दीप्यमानैः नित्यं हारत्रयीते परशिवरसिके चेतसि द्योततां नः करसरसि जनाले विस्फुरत् कान्तिजाले विलसदमलशोभे चञ्चदी साक्षिलोभे विविधमणिमयूखोद्भासितं देवि दुर्गे कनककटकयुग्मं बाहुयुग्मे निधेहि व्यालम्बमानसितपट्टकगुच्छशोभि स्फूर्जन्मणिघटितहारविरोचमानं मातर्महेशमहिले तव बाहुमूले केयूरकद्वयमिदं विनिवेशयामि विततनिजमयूखैर्निर्मितामिन्द्रनीलैः विजितकमलनालालीनमत्तालिमालाम् मणिगणखचिताभ्यां कङ्कणाभ्यामुपेतां
कलयवलयराजीन् हस्तमूले महेशि नीलपट्टमृदुगुच्छशोभितां बद्धनैकमणिजालमञ्जुलाम् अर्पयामि वलयात् पुरःसरे विस्फुरत्कनकतैतृपालिकाम् आलवालमिव पुष्पधन्वना बालविद्रुमलतासु निर्मितम् अङ्गुलीषु विनिधीयतां शनैः अङ्गुलीयकमिदं मदर्पितं विचितहरमनोभूमत्तमातङ्गकुम्भस्थलविलुलित पूजत्किङ्किणीजालतुल्याम् अविरतकलनादैरीसचेतोहरन्तीं विविधमणिनिबद्धां मेखलामर्चयामि व्यालम्बमानवरमौक्तिकगुच्छशोभि बिभ्राजिहाटकपुटद्वयशोभमानं हेम्ना विनिर्मितमनेकमणिप्रबन्धं नीवीनिबन्धनगुणं विनिवेदयामि विनिहितनवलाक्षा पङ्कबालातपौखे मरकतमणिराजी मञ्जुमञ्जीरघोषे अरुणमणिसमुद्यत्कान्तिधारा विचित्र तव चरणसरोजे हंसकः प्रीतिमेतु निबद्धशितिपट्टकप्रवरगुच्छसंशोभितां कलक्वणितमञ्जुलां गिरिसचित्तसम्मोहिनीम् अमन्दमणिमण्डली विमलकान्तिकिन्मीरितां निधेहि पदपङ्कजे कनकघुङ्घुरूमम्बिके विस्फुरत्सहजरागरञ्जिते सिञ्जितेन कलितां सखीजनैः पद्मरागमणिनूपुरद्वयीमर्पयामि तव पादपङ्कजे पदाम्बुजमुपासितुं परिगतेन शीतांशुना कृतां तनुपरम्परामिव दिनान्तरागारुणां महेशि नवयावकद्रवभरेण शोणीकृतां नमामि नखमण्डलीं चरणपङ्कजस्थां तव आरक्तश्वेतपीतस्फुरदुरु कुसुमैश्चित्रितां पट्टसूत्रैः देवस्त्रीभिः प्रयत्नादगरुसमुदितैर्धूपितां दिव्यधूपैः उद्यद्गन्धान्धपुष्पं धय निवह समारब्धझङ्कारगीतां चञ्चत्कल्हारमालां परशिवरसिके कण्ठपीठेऽर्पयामि गृहाण परमामृतं कनकपात्रसंस्थापितं समर्पय मुखाम्बुजे विमलवीटिकामम्बिके विलोकय मुखाम्बुजं मुकुरमण्डले निर्मले निधेहि मणिपादुकोपरि पदाम्बुजं सुन्दरी आलम्ब्य स्वसखीं करेण शनकै सिंहासनादुत्थिता कूजन्मन्दमराळमञ्जुलगति प्रोल्लासि भूषाम्बरा आनन्दप्रतिपादकैरुपनिषद्वाक्यैस्तुता वेधसा मच्चित्ते स्थिरतामुपैतु गिरिजा यान्ति सभामण्टपं चलन्त्यामम्बायां प्रचलति समस्ते परिजने सवेगं संयाते कनकलतिकालङ्कृतिभरे समं तादुत्तालस्फुरितपदसम्पातजनितैर्क्षणत्कारैस्तारैर्क्षणझणितमासीन्मणिगृहं चञ्चद्वेत्रकराभिरङ्गविलसत् भूषाम्बराभिः पुरो यान्तीभिः परिचारिकाभिरमरव्राते समुत्सारिते रुद्धे निर्भरसुन्दरीभिरभितः कक्ष्यान्तरे निर्गतं वन्दे नन्दितशम्भुनिर्मलचिदानन्दैकरूपं महः वेदाः पादतले पतत्ययमसौ विष्णुर्नमत्यग्रतः शम्भुर्देहि दृगं चलं सुरपतिं दूरस्थमालोकय इत्येवं परिचारिकाभिरुदिते सम्माननां कुर्वती दृग्द्वन्द्वेन यथोचितं भगवती भूयार्विभूत्यै मम
मन्दं चारणसुन्दरीभिरभितो यान्तीभिरुत्कण्ठया नामोच्चारणपूर्वकं प्रतिदिशं प्रत्येकमावेदितान् वेगादक्षिपथं गतां सुरगणानालोकयन्ती शनैः दित्सन्ति चरणाम्बुजं पथि जगत् पायान् महेशप्रिया अग्रे केचन पार्श्वयोः कतिपये पृष्ठे परे प्रस्थिताः आकाशे समवस्थिताः कतिपये दिक्षु स्थिताश्चापरे सम्मर्दं शनकैरपाश्च पुरतो दण्डप्रणामान् मुहुः कुर्वाणाः कतिचित् सुरा गिरिसुते दृक्पातमिच्छन्ति ते अग्रे गायति किन्नरी कलपदं गन्धर्वकान्ताश्चनैः आतोद्यानि च वादयन्ति मधुरं सव्यापसव्यस्थिताः कूजन्नूपुरनादमञ्जुपुरतो नृत्यन्ति दिव्याङ्गना गच्छन्तः परितस्तुवन्ति निगमस्तुत्या विरिञ्च्यादयः कस्मैचित् सुचिरादुपासितमहामन्त्रौघ सिद्धिक्रमा देकस्मै भवनिस्पृहाय परमानन्दस्वरूपं गतिम् अन्यस्मै विषयानुरक्तमनसे दीनाय दुःखापहं द्रव्यं द्वारमुपाश्रिताय ददतीं वन्दामहे सुन्दरीं नम्रीभूय कृताञ्जलिप्रकटित प्रेम प्रसन्नानने मन्दं गच्छति सन्निधौ सविनयात् सोत्कण्ठमोघत्रये नानामन्त्रगणं तदर्थमखिलं तत्साधनं तत्फलं व्याचक्षाणमुदग्रकान्तिकलये यत्किञ्चिदाद्यं महः तव दहनसदृक्षैरीक्षणैरेव चक्षुः निखिलपशुजनानां भीषयद्भीषणास्यं कृतवसति परेश प्रेयसि द्वारि नित्यं शरभमिथुनमुच्चैर्भक्तियुक्तो नतोऽस्मि कल्पान्ते सरसैकदा समुदितानेकार्कतुल्यप्रभां रत्नस्तम्भनिबद्धकाञ्चनगुण स्फूर्जद्विमानोत्तमां कर्पूरा गुरुगर्भवर्तिकलिका प्राप्तप्रदीपावळीं श्रीचक्राकृतिमुल्लसन्मणिगणां वन्दामहे वेदिकां स्वस्थानस्थितदेवतागणवृते बिन्दौ मुदा स्थापितं नानारत्नविराजहेमविलसत्कान्तिच्छटादुर्दिनं चञ्चत्कौसुमतूलिकासनवृतं कामेश्वराधिष्ठितं नित्यानन्दनिदानमम्ब सततं वन्दे च सिंहासनं वदद्भिरभितो मुदा जय जयेति बृन्दारकैः कृताञ्जलिपरम्परां विदधति कृतार्धां दृशा अमन्दमणिमण्डलीखचितहेमसिंहासनं सखीजनसमावृतं समधितिष्ठदाक्षायणी कर्पूरादिकवस्तुजातमखिलं सौवर्णभृङ्गारकं ताम्बूलस्य करण्डकं मणिमयं चेलाञ्चलं दर्पणं विस्फूर्जन्मणिपादुके च दधति सिंहासनस्याभितः तिष्ठन्ति परिचारिकास्तव सदा वन्दामहे सुन्दरि त्वदमलपुरुषद्यत्कान्तिकल्लोलजालैः स्फुटमिव दधतीभिर्बाहुविक्षेपलीलाम् मुहुरपि च विधूते चामरग्राहिणीभिः सितकरकरशुभ्रे चामरे चालयामि प्रान्तस्फुरद्विमलमौक्तिकगुच्छजालं चञ्चन्महामणिविचित्रितहेमदण्डम् उद्यत्सहस्रकरमण्डलचारुहेमच्छत्रं महेशमहिले विनिवेशयामि उद्यत्तावकदेहकान्तिपटलि सिन्दूरपूरप्रभा शोणीभूतमुदग्रलोहितमणिच्छेदानुकारिच्छवि दूरादादरनिर्मिताञ्जलिपुटैरालोक्यमानं
सुरव्यूहैः काञ्चनमातपत्रमतुलं वन्दामहे सुन्दरं सन्तुष्टां परमामृतेन विलसत् कामेश्वराङ्कस्थितां पुष्पौघैरभिपूजितां भगवतीं त्वावन्दमाना मुदा स्फूर्जत्तावकदेहरश्मिकलन प्राप्तस्वरूपाभिधा श्रीचक्रावरणस्थिता सविनयं वन्दामहे देवताः आधारशक्त्यादिकमाकलय्य मध्ये समस्ताधिकयोगिनीं च मित्रे सनाथादिकमत्र नाथ चतुष्टयं शैलसुते नतोऽस्मि त्रिपुरासुधार्णवासनमारभ्य त्रिपुरामलिनीं यावत् आवरणाष्टकसंस्थितमासनषट्कं नमामि परमेशि ईशान्ये गणपं स्मरामि विचरद्विघ्नान्तकारच्छिदं वायव्ये वटुकं च कज्जलरुचि व्यालोपवीतान्वितं नैऋते महिषासुरप्रमथिनीं दुर्गां च सम्पूजयन्नाग्नेयेऽखिलभक्तरक्षणपरं क्षेत्राधिनाथं भजे उड्याणजालन्धरकामरूपपीठानिमान् कामगिरिप्रसक्तान् त्रिकोणदक्षाग्रिमसव्यभागमध्यस्थितां सिद्धिकरान् नमामि लोकेशः पृथिवीपतिर्निगदितो विष्णुर्जलानां प्रभुः तेजोनाथ उमापतिश्च मरुतामीशस्तथा चेश्वरः आकाशाधिपतिः सदाशिव इति प्रेताभिधामागता नेतांश्चक्रबहिस्थितान् सुरगणान् वन्दामहे सादरं तारानाथकलाप्रवेशनिगम व्याजाद्गता सुप्रथं त्रैलोक्ये तिथिषु प्रवर्तितकलाकाष्ठादिकालक्रमं रत्नालङ्कृतिचित्रवस्त्रललितं कामेश्वरीपूर्वकं नित्या षोडशकं नमामि लसितं चक्रात्मनोरन्तरे हृदि भावितदैवतं प्रयत्नाभ्युपदेशानुगृहीत भक्तसङ्घं स्वगुरुक्रमसंज्ञचक्रराजस्थितमोघत्रय मानतोऽस्मि मूर्ध्ना हृदयमधशिरःशिखाखिलाद्ये कवचमधो नयनत्रयं च देवी मुनिजनपरिचिन्तितं तथास्त्रं स्फुरतु सदा हृदये षडङ्गमेतत् त्रैलोक्यमोहनमिति प्रथिते तु चक्रे चञ्चद्विभूषणगणत्रिपुराधिवासे रेखात्रये स्थितवती रणिमादिसिद्धिः मुद्रा नमामि सततं प्रकटाभिदास्ताः सर्वाशा परिपूरके वसुदलद्वन्द्वेन विभ्राजिते विस्फुज्य त्रिपुरेश्वरी निवसतौ चक्रे स्थिता नित्यसः कामाकर्षिणि कादयो मणिगण भ्राजिष्णुदिव्याम्बरा योगिन्यः प्रदिशन्तु काङ्क्षितफलं विख्यातगुप्ताभिधाः महेशि वसुभिर्दलैर्लपति सर्वसंक्षोभणे विभूषणगणस्फुरत्रिपुरसुन्दरी सद्मनि अनङ्गकुसुमादयो विविधभूषणोद्भासिता दिशन्तु मम काङ्क्षितं तनुनराश्च गुप्ताभिधाः लसद्युगदशारके स्फुरति सर्वसौभाग्यदे शुभाभरणभूषितत्रिपुरवासिनी मन्दिरे स्थिता दधतु मङ्गलं सुभग सर्वसंक्षोभिणी मुखाः सकलसिद्धयो विदित सम्प्रदायाभिधाः बहिर्दशारे सर्वार्धसाधके त्रिपुराश्रयाः कुलकौलाभिधाः पान्तु सर्वसिद्धिप्रदायकाः अन्तःशोभिदशारकेति ललिते सर्वादिरक्षाकरे मालिन्या त्रिपुराद्यया विरचिता वासे स्थितं नित्यसः नानारत्नविभूषणं मणिगण भ्राजिष्णुदिव्याम्बरं
सर्वज्ञादिकशक्तिबृन्दमनिशं वन्दे निगर्भाभिदं सर्वरोगहरेष्टारे त्रिपुरासिद्धयान्विते रहस्ययोगिनिर्नित्यं वसिन्याद्या नमाम्यहं च्यूताशोकविकासिकेतकरजः प्रोद्भासि नीलाम्बुज प्रस्फुजन्नवमल्लिका समुदितैः पुष्पैः शरानिर्मितान् रम्यं पुष्पशरासनं सुललितं पाशं तथा चाङ्कुशं वन्दे तावकमायुधं परशिवे चक्रान्तराले स्थितं त्रिकोण उदितप्रभे जगति सर्वसिद्धिप्रदे युते त्रिपुरयाम्बया स्थितवती च कामेश्वरी तनोतु मम मङ्गलं सकलशर्मवज्रेश्वरी करोतु भगमालिनी स्फुरतु मामके चेतसि सर्वानन्दमये समस्तजगतामाकाङ्क्षिते बैन्दवे भैरव्या त्रिपुराद्वया विरचिता वासे स्थिता सुन्दरी आनन्दोल्लसिते क्षणा मणिगणभ्राजिष्णुभूषाम्बरा विस्फुजद्वदना परापररहस्या पातु मां योगिनी उल्लसत्कनककान्तिभासुरं सौरभस्फुरणवासिताम्बरं दूरतः परिहृतं मधुव्रतैः अर्पयामि तव देवि चम्पकं वैरमुद्धतमपास्य शम्भुना मस्तके विनिहितं कलाच्छलात् गन्धलुब्धमधुपाश्रितं सदा केतकी कुसुममर्पयामि ते चूर्णीकृतं द्रागिव पद्मजेन त्वदानन स्पर्धिसुधांशुबिम्बं समर्पयामि स्फुटमञ्जलिस्थं विकासिजाती कुसुमोत्करं ते अगरुबहुलधूपाजस्रसौरभ्यरम्यां मरकतमणिराजिराजिहारिस्रगाभां दिशि विदिशि विसर्पद्गन्धलुब्धा विमालां वकुलकुसुममालां कण्ठपीठेऽर्पयामि ईकारोर्ध्वगबिन्दुराननमधो बिन्दुद्वयं च स्तनौ त्रैलोक्ये गुरुगम्यमेतदखिलं हार्दं च रेखात्मकम् इत्थं कामकलात्मिकां भगवती मन्तः समाराधय आराधयन्नानन्दाम्बुधिमज्जने प्रलभतामानन्दधु सज्जनः धूपं ते गुरुसम्भवं भगवति प्रोलासि गन्धोद्धुरं दीपं चैव निवेदयामि महसा हार्दान्धकारच्छिदं रत्नस्वर्णविनिर्मितेषु परितः पात्रेषु संस्थापितं नैवेद्यं विनिवेदयामि परमानन्दात्मके सुन्दरी जातीकोरकतुल्यमोदनमिदं सौवर्णपात्रे स्थितं शुद्धान्नं शुचिमुद्गमाशचणकोद्भूतास्तथा सूपकाः प्राज्यं माहिषमाद्यमुत्तममिदं हैयङ्गवीनं पृथक् पात्रेषु प्रतिपादितं परशिवे तत्सर्वमङ्गीकुरु शिम्बीसूरणशकबिम्बबृहति कूष्माण्डकोशातकी वृन्ताकानि पटोलकानि मृदुना सम्पादितान्यग्निना सम्पन्नानि च वेनवारविसरैर्दिव्यानि भक्त्या कृता न्यग्रे ते विनिवेदयामि गिरिजे सौवर्णपात्रव्रजे निम्बूकार्द्रकचोतकन्दकदळी कोशातकी कर्कटी धात्री बिल्वकरीरकैर्विरचितान्यानन्दचिद्विग्रहे राजीभिः कटुतैलसैन्धवहरिद्राभिः स्थितान् पातये संधानानि निवेदयामि गिरिजे भूरि प्रकाराणि ते सितयां चितलड्डुकव्रजान् मृदुपूपान् मृदुलांश्च पूरिकाः परमान्नमिदं च पार्वती प्रणयेन प्रतिपादयामि ते दुग्धमेतदनले सुसाधितं चन्द्रमण्डलनिभं तथा दधि
फाणितुः शिखरिणीं सितासितां सर्वमम्ब विनिवेदयामि ते। अग्रे ते विनिवेद्य सर्वममितं नैवेद्यमङ्गीकुरु ज्ञात्वा तत्त्वचतुष्टयं प्रथमतो मन्ये सुतृप्तां ततः देवीं त्वां परिशिष्टमम्ब कनकामत्रेषु संस्थापितं शक्तिभ्यः समुपाहरामि सकलं देवेशि शम्भुप्रिये। वामेन स्वर्णपात्रीमनुपमपरमान्नेन पूर्णां दधानामन्येन स्वर्णदर्वीं निजजनहृदयाभीष्टदां धारयन्तीं सिन्दूरारक्तवस्त्रां विविधमणिलसद्भूषणां मेचकाङ्गीं तिष्ठन्तीमग्रतस्ते मधुमदमुदितामन्नपूर्णां नमामि। पङ्क्त्योपविष्टान् परितस्तु चक्रं शक्त्या स्वया लिङ्गितवामभागान् सर्वोपचारैः परिपूज्य भक्त्या तवान्तिके पारिषदान् नमामि। परमामृतमत्तसुन्दरी गणमध्यस्थितमर्कभास्वरं परमामृतघूर्णिते क्षणं किमपि ज्योतिरुपास्महे परं दृश्यते तव मुखाम्बुजं शिवे श्रूयते स्फुटमनाहतध्वनिः अर्चने तव गिरामगोचरे न प्रयाति विषयान्तरं मनः त्वन्मुखाम्बुजविलेखनोल्लसत् प्रेमनिश्चलविलोचनद्वयीम् उन्मनीमुपगतां सभामिमां भावयामि परमेशि तावकीं चक्षुः पश्यतु नेह किञ्चन परं घ्राणं न वा जिघ्रतु श्रोत्रं हन्तः शृणोतु न त्वगपि न स्पर्शं समालम्बतां जिह्वा वेत्तु न वारसं मम परं युष्मत्स्वरूपामृते नित्यानन्दविघूर्णमाननयने नित्यं मनोमज्जतु यस्त्वां पश्यति पार्वती प्रतिदिनं ध्यानेन तेजोमयीं मन्ये सुन्दरि तत्त्वमेतदखिलं वेदेषु निष्ठाङ्गतं यस्तस्मिन् समये तवार्चनविधावानन्द सान्द्राशयो यातोऽहं तदभिन्नतां परशिवे सोऽयं प्रसादस्तव गणाधिनाथं वटुकं च योगिनी क्षेत्राधिनाथं च विदग्धचतुष्टये सर्वोपचारैः परिपूज्य भक्तितो निवेदयामो बलिमुक्तयुक्तिभिः वीणामुपान्ते खलु वादयन्त्यै निवेद्य शेषं खलु शेषिकायै सौवर्णभृङ्गारविनिर्गतेन जलेन शुद्धा च मनं विधेहि ताम्बूलं विनिवेदयामि विलसत् कर्पूरकस्तूरिका जातीपूगलवङ्गचूर्णखदिरैर्भक्त्या समुल्लासितं स्फूर्जद्रत्नसमुद्गक प्रणिहितं सौवर्णपात्रे स्थितैः दीपैरुज्ज्वलमन्नचूर्णरचितैरारार्तिकं गृह्यताम् काचिद्गायति किन्नरी कलपदं वाद्यं दधानोर्वशी रम्भा नृत्यति केलिमञ्जुलपदं मातः पुरस्तात्तव कृत्यं प्रोज्झ्य सुरस्त्रियो मधुमद व्याघूर्णमाने क्षणं नित्यानन्दसुधाम्बुधिं तव मुखं पश्यन्ति हृष्यन्ति च ताम्बूलोद्भासि वक्त्रैः त्वदमलवदनालोकनोल्लासि नेत्रैः चक्रस्थैः शक्तिसङ्घैः परिहृतविषया सङ्गमाकर्ण्यमानं गीतज्ञाभिः प्रकामं मधुरसमधुरं वादितं किन्नरीभिः वीणाझङ्कारनादं कलय परशिवानन्दसन्धानहेतोः अर्चाविधौ ज्ञानलवोऽपि दूरे दूरे तदा पादकवस्तु जातं प्रदक्षिणीकृत्य ततोर्चनं ते पञ्चोपचारात्मकमर्पयामि यथेप्सितमनोगत प्रकटितोपचारार्चितां निजावरणदेवतागणवृतां सुरेशस्थितां कृताञ्जलिपुटो मुहुः कलितभूमिरष्टाङ्गकैः
नमामि भगवत्यहं त्रिपुरसुन्दरी त्राहि मां विज्ञप्तिरवधेहि मे सुमहता यत्नेन ते सन्निधिं प्राप्तं मामिह कान्तिसीकमधुना मातर्न दूरीकुरु चित्तं त्वत्पदभावने व्यभिचरे दृग्वाक्च मे जातु चेत् तत्सौम्ये स्वगुणैर्बधानन यथा भूयो विनिर्गच्छति क्वाहं मन्दमतिः क्व चेदमखिलैरेकान्तभक्तैस्तुतं ध्यातं देवि तथापि ते स्वमनसा श्रीपादुकापूजनं कादाचित् कमदीयचिन्तनविधौ सन्तुष्टया शर्मदं स्तोत्रं देवतया तया प्रकटितं मन्ये मदीयानने नित्यार्चनमिदं चित्ते भाव्यमानं सदा मया निबद्धं विविधैः पद्यैरनुगृह्णातु सुन्दरी नित्यार्चनमिदं चित्ते भाव्यमानं सदा मया निबद्धं विविधैः पद्यैरनुगृह्णातु सुन्दरी इति श्रीमदादिशङ्कराचार्यविरचिता श्रीत्रिपुरसुन्दरी मानसपूजास्तोत्रम्।